अथ श्रीसूक्तम् ॐ ह्रीं हिरण्यवर्णां हरिणीं सुवर्णतसजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपवये श्रीमादेवी जुष्टां कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपवये श्रियां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनेमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेण सतां तां वृणोमि आदित्यवर्णे तपसो जातो वनस्पतिस्तः वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्यामणिना सह प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासां लां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसवृद्धिं च सर्वां निर्णय मे गृहात् गन्धद्वारां दुराधसां नित्यपुष्टां करिष्यिणीं ईश्वरीं सर्वभूतानां तामिहोपवये श्रियम् मनसा कामाकुतिं वाचा सत्यमसिमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां सह कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः सृजन्तु स्निग्धानि चिक्लीता वस मे गृहे निज देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतिं गावो दास्यो स्वान्विन्देयं पुरुषानहम् यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सुसूक्तं पञ्चदशचञ्च श्रीकामः सततं जपेत् शीर्ष्यते लक्ष्मीश्च पत्न्या वहोरात्रे पारसवे नक्षत्राणि रूपमस्मिनोऽव्यात्तं वा इष्णन्निखाणा मुम्मैखाणा सर्वलोकं मयिखाणा जगदम्बार्पणमस्तु।